सहस्रदा बाहुवोस्तवैहेदयः तासामीशानो बहवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याः तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवा शितिघण्टाः शर्वादः क्षमाचराः नीलग्रीवा शितिघण्टादिबहुं रुद्रा उपश्रुताः ये वृक्षेषु सस्पेञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखाशकवर्धिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथांपदि रक्षय ऐलभृदा यव्युदः ये तीर्थानि प्रचरन्ति शुकावन्त निजङ्गिनः या एतावन्तश्च भूयागं षश्च दिशो रुद्रावितस्तिरे तेषागं सहस्रयोजने वदन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि यशामन्नौवाथो वशमिषवस्तेभ्यो दश प्राची दश दक्षिणा दश प्रतीचि दशोदीचि दशोद्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्त्विष्मो यश्च न त्वेष्टितौ वो झम्भे ददामि।